वन्दे जगत्कारणं वन्दे पन्न वन्दे पशुनां पतिं वन्दे सूर्यशशाकबलिनयनं मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च भरदं वन्दे शिवं शङ्करम् ॐ मृत्युञ्जयाय रुद्राय नीलकण्ठाय शम्भवे अमृतेशाय शर्वाय य ते नमः नमस्ते भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमान् महादेवाय नमः ॐ नमः शम्भवाय च मयोपवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ तिरम्बकं यजामहे सुगन्धिं पुषिवर्दनं पूर्वारुपमेव बन्धनान् मृत्योर्मोक्ष्यमामृतान् नागेन्द्रभाराय त्रिलोचनाय तस्माकराय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय न्दनचर्चिताय नन्दीश्वर प्रवधनाथ महेश्वराय बहुपुष्य सुपूजिताय तस्मै मकाराय नमः शिवाय शिवाय गौरीवदनाजवृन्द सूर्याय लक्षाध्वरनाशकाय श्रीनीलकण्ठाय वृषध्वजाय तस्मै शिकाराय नमः शिवाय वशिष्य तस्मेयकाराय नमः शिवाय पञ्चाक्षरविलम्पूम्यं यः पठेत शिवसन्निधौ शिवलोको वाते शिवे मोदते